भक्तपरिपालकं भक्तोद्धारकं भवतापहरणं अप्पाजि श्री गुरुपादुकाभ्यं तापत्रयनिवारणं भवभयनिवारकं निजबन्धुबान्धवम् अप्पाजि श्री गुरुपादुकाभ्यं सत्यसाकारं सद्गुणसम्पन्नं सर्वबन्धविमुक्तम् अप्पाजि श्री गुरुपादुकाभ्यं भक्तजनप्रीतं निजभक्तवत्सलं भक्तहृदयनिवासम् अप्पाजि श्री गुरुपादुकाभ्यम् अमृतहस्तम् अभयप्रदायकं महाशक्तिनेत्रम् अप्पाजि श्री गुरुपादुकाभ्यम् आनन्दसागरम् अनन्तव्यापकम् अविनाशिरूपम् अप्पाजि श्री गुरुपादुकाभ्यं दारिद्र्यनाशनं दुरितनिवारकं दीनोद्धारकम् अप्पाजि श्री गुरुपादुकाभ्यं सुज्ञानबोधकं धर्मप्रवर्तकं देवमानवरूपम् अप्पाजि श्री गुरुपादुकाभ्यं श्रीललितस्वरूपं माता सुपुत्रं हसन्मुखरूपम् अप्पाजि श्री गुरुपादुकाभ्यं सद्गुरुविरजानन्दशिष्यं साधकರಿಗೆ स्फूर्तिं समचित्तवन्तं अप्पाजि श्री गुरुपादुकाभ्यं श्रीचक्रपूजितं श्रीमाता उपासकं सञ्चारप्रियम् अप्पाजि श्री गुरुपादुकाभ्यं सर्वजनहितचिन्तकं सर्वोद्धारकं करुणामूर्तिम् अप्पाजि श्री गुरुपादुकाभ्यं मातापितस्वरूपं मङ्गलदायकं मातुमनबुद्धिगे दूरकम् अप्पाजि श्री गुरुपादुकाभ्यं सिद्धिमन्त्रदातारां सिद्धावधूतं श्रीरक्षाप्रदायकम् अप्पाजि श्री गुरुपादुकाभ्यं सङ्कष्टनिवारकं सर्वफलप्रदायकं सच्चित्सुखात्मम् अप्पाजि श्री गुरुपादुकाभ्यं सत्सङ्गदायकं सद्भक्तरजीवं सत्यस्वरूपम् अप्पाजि श्री गुरुपादुकाभ्यं नित्यनिर्मलं सकलभक्तरपूजितं परमपवित्रम् अप्पाजि श्री गुरुपादुकाभ्यं लोककल्याणार्थं गुरु अप्पाजी जननं सतत नुडि दिव्यस्तोत्रं श्री गुरु अप्पाजी चरणारकर्पितम्।